नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवध महाकाव्यस्य प्रथम सर्गस्य अष्टम भागस्य प्रश्नोत्तरस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। योगदर्शने कति तत्वानि सन्ति? पंचविंशति तत्वानि पुराण तत्वविदः के भवन्ति। कपिल याज्ञवल्क्यादयः। पुरातनम् इत्यस्यार्थः कः? पुराणम् अथवा सनातनम्। सनातनः कः? भगवान् श्रीकृष्णः। निवेशयामास कीदृशोऽयं प्रयोगः निजन्त प्रयोगः। हेला का लीला फणाभृत् कः? सर्पः। ओकस इत्यस्यार्थः कः? पाताललोकः अथवा गृहम्। जगत्त्रयेकस्थपतिः कः? श्रीकृष्णः। अहीश्वरः कः? वासुकी अथवा अनन्तः। पृथिवीं कः स्वफणेन धरति? सर्पराज वासुकी। कस्मिन् अवतारे श्रीकृष्णः पृथिव्याः भारम् अवहत्? वराहावतारे। पाताललोके के वसन्ति सर्पाः? श्रीकृष्णः कस्य फणस्योपरि स्थित्वा अनृत्यत? सर्पराज वासुकेः। भूतलं कस्मिन् लोके अंतर्भवति? अधोलोके। अनन्यगुरुवी का? श्रीकृष्णः। पुराणमूर्तिः का? श्रीकृष्णः। कस्य महिमा अवगम्यते? श्रीकृष्णस्य। केवलः शब्दस्यार्थः कः? कृच्छ्नाः। सुराः के देवाः? असुराः के दैत्याः? भवः कः? संसारः। भवच्छित् कः? श्रीकृष्णः। मनुष्यजन्मा इत्यस्यार्थः कः? मानव शरीरधारी। भवच्छेदकरः कः? श्रीकृष्णः। ज्ञानेश्वर्यादिगुणवान् कः? श्रीकृष्णः। अघः शब्दस्यार्थः कः? तिरस्कारः तथा पापश्च। दिव्य शरीरधारी कः? श्रीकृष्णः। श्रीकृष्णः कस्मात् सुरासुरान् तिरस्करोत्? ज्ञानगुणात्। महिमा अत्र प्रत्ययः कः? इमनिच् प्रत्ययः। लघु शब्दस्यार्थः कः? अल्पः अथवा न्यूनः अथवा शीघ्रम्। पृथिव्याः अतिभारं कः? लघ्वकरोत्? श्रीकृष्णः। भंगुरा का? भग्ना। त्रिदिवः कः? स्वर्गः। त्रिदिवात् कः? अवातरत्? श्रीकृष्णः। लोकत्रितयं केन उदूढम्? श्रीकृष्णेन। गुरु शब्दस्यार्थः कः? भाराक्रांतः। धरित्री का? पृथिवी। तराम इत्युक्ते किम्? अतिशयेन। क्रियते तराम त्वया। अत्र त्वया इत्युक्ते केन? श्रीकृष्णेन। धरित्रीं
कः लघु गुरु च करोति श्री कृष्णः निज शब्दस्यार्थः कः स्वीयः अथवा स्वकीयः ओजः इत्युक्ते किं तेजः जगद्दुवः के राक्षसाः कंसादयः उज्जासयितुम् इत्युक्ते किं हिंसितुम् समाहित शब्दस्यार्थः कः समाधिनिष्ठाः ईशः कः श्रीकृष्णः अन्यपक्षे शिवः कंसारी कः श्रीकृष्णः कंसद्विष कः श्रीकृष्णः स्याः कथमीशः मादृशाम् अत्र मादृशाम् पदेन केषां ग्रहणं क्रियते नारद समान चर्म चक्षुयुक्त प्राणिनां ग्रहणं क्रियते उपप्लुतम् इत्युक्ते किं पीडितं विश्वम्भरः कः विष्णोः ईशीषे इत्युक्ते किं समर्थोषि हरुते शब्द योगे का विभक्तिर्भवति पंचमी रविः कः सूर्यः क्षपा का रात्रिः तमः किम अंधकारः कांड शब्दस्यार्थः कः संतानः मलीमसम् इत्युक्ते किं मलिनम् अद्य एतावत् पर्यन्तम् अष्टम भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः नवम भागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।